श्रीराघवस्तोत्रम् इन्द्रनीलाचलश्यामामिन्दीवरदृगज्ज्वलम् इन्द्रादिदैवतैः सेव्या मीडे राघवनन्दनं पालिताखिलदेवौघं पद्मगर्भं सनातनं पीनवक्षस्थलं वन्दे पूर्णं राघवनन्दनं दशग्रीवारिपुं भद्रं दावतुल्यं सुरद्विषां दण्डकामुनिमुख्यानां दत्ताभयमुपास्महे कस्तूरीतिलकाभासं कर्पूरानिकराकृतिं कातरीकृतदैत्यौघं कलये रघुनन्दनं करदूषणहन्तारं करवीर्याम्बुजोज्ज्वलं करकोदण्डहस्तं च कस्वरूपामुपास्महे गजविक्रान्तगमनं गजार्तिहरतेजसं गम्भीरसत्त्वमैक्ष्वाकं गच्छामि शरणं सदा गणराजीलसद्देहं गणपीताम्बरोज्ज्वलं गुहुत्कारद्रुतरक्षौघं प्रपद्ये रघुनन्दनं चलपीताम्बराभासं चलकिङ्किणिभूषितं चन्द्रबिम्बमुखं वन्दे चतुरं रघुनन्दनं सुस्मितां चितवक्त्राब्जं सुनूपुरपदद्वयं सुदीर्घबाहुयुगलं सुनाभिं राघवं भजे हसिताञ्चितनेत्राब्जं हताखिलसुरद्विषं हरिं रविकुलोद्भूतं हाटकालङ्कृतं भजे रविकोटिनिभं शान्तं राघवाणामलङ्कृतिं रक्षोगणयुगान्ताग्निं रामचन्द्रमुपास्महे लक्ष्मीसमाश्रितोरस्कं लावण्यमधुराकृतिं लसदिन्दीवरश्यामं लक्ष्मणाग्रजमाश्रये वालीप्रमथनाकारं वालीसूनुसहायिनं वरपीताम्बराभासं वन्दे राघवभूषणं शमिताखिलपापौघं शान्त्यादिगुणवारिधिं शतपत्रदृशं वन्दे शुभं दशरथात्मजं कुन्दकुड्मलदन्ताभं कुङ्कुमाङ्कितवक्षसं कुसुम्बवस्त्रसंवीतं पुत्रं राघवमाश्रये मल्लिकामालतीजाति माधवी पुष्पशोभितं महनीयमहं वन्दे महतां कीर्तिवर्धनम् इदं यो राघवस्तोत्रं नरः पठति भक्तिमान् मुक्तः संसृतिबद्धार्ति स याति परमं पदम् इति श्रीराघवस्तोत्रं सम्पूर्णम्।